विशुद्धं परं सच्चिदानन्दरूपं गुणागारमादारहीनं वरेण नं। महान्तं दिभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं राम रामं भगवती शिवं नित्यमेकं विदंकार्यम् सुकाकारमाकार शून्यं सुमान्यं महेशं करेशं सुरेशं परेशं नरेशं निरीशं महीशं प्रबद्धे यदा वर्णयत्कर्णमो इन्द्रकाले शिवो राम रामेति रामेति काशम् तदेहं परं तारकब्रह्मरूपं भजेऽहम्बेहं भजेहं भजेहम् महारत्नपीठेषु वेदैकमूलसुकासीनमादित्यकोटिप्रकाशं सदा लक्ष्मणो जानकीलक्ष्मनोतमेकं सदा रामचन्द्रं भजेहं भजेहम् मञ्जीरपादारविन्दं लसन्मे कलाचारु महारत्नहारो लसत् कौस्तुभागं नीमी लोलमारम् लसच्चन्द्रिका स्मेर शोणादरागं समुद्य पदङ्गेन्द्रोट्यप्रकाशम् ब्रह्म रुद्रादिकोटिरत्न सुरतान्तिताङ्गी पुरःप्राचयीनाञ्जनेयादिभक्ता स्वचिन्मुद्रया भद्रय बोधयन्तं भजेहं भजेहं सदा रामचन्द्रं त्वदन्यं न मन्ये न मन्ये न मन्ये यदा मत्समीपं कृतान्तः समेध प्रचण्ड प्रगोभे बटैर्भीषयेम तदा विष्करोषि स्वरूपं सदा पद् प्रणाशं सखो दण्डबाणम् निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकहीनन्दनेन स्वशक्त्यानुभक्त्या च संसीयमाण स्वभक्ता प्रकण् कविषे महेशे रणेकैरणेकैश्च राम प्रसीद नमस्ते नमोऽस्विश राम प्रसीद प्रसादि प्रसादि प्रकाशं प्रभो माम् त्वमेवासि दैवम् परं मेयजेहम् सुचैतन्यमे दन्यन्नमये यगोभूदमेयं वियुद्वायुवेयः जलो व्याधिकार्यं सरञ्चाचरं च नमः तस्मै नमो देवदेवाय रामाय तुव्यं नमो जानकीजीवितेशाय तुभ्य नमः पुण्डलीकाय दाक्षाय तुव्यम् नमो भक्तियुक्तारुदत्ताय तुव्यं नमो पुण्यपुञ्जी कलत्याय तुव्यं नमो वेदवेद्याय कात्याय पुंजे नम सुन्दरायेन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभुक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वचेत्रे नमो नमो विश्वमात्रे नमस्ते नमस्ते समस्त प्रवञ्ज प्रभोग प्रयोग प्रमाणप्रवीण मदीयं मनस्व भगद्वन्द्वसेवा वितातुं प्रवृत्तम् सुचैतन्यसिद्धे शिलाभि क्षमासन् प्रसादातिचैतन्यमादत्र राम नरस्वद्भदद्वन्द्वसेवाभिदान सुतैतन्यमेति किञ्चित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन् यन्वं रामचन्द्र भवन्तं भवान्तं भयन्तं भजन्तोः लभन्ते विधातन्न पश्यन्ततोन्ते सपुण्यः सगण्यः शरण्यो ममायम् नरो वेदयो देवचूडामणिन्वां सदाकारमेकं चितानन्दरूपं मनोवादगम्यं परन्दामराम प्रचण्डप्रभप्रभावाभिभूत प्रभोदारि वीर प्रभो रामचन्द्र बलं दे गतं वन्यदे वै यदुकिचन्दीश को दण्डदण्डः दशग्रीवमुक्त्रं स्वपुत्रं समित्रं सहि रक्षो गणेशम् भवन्तं विना राम वीरो नरो वा सुरो वामरो वा, वा जयेत्कस्त्रि लोक्याम् सदा राम रामेति रामा ते सदा राममानन्द निश्यन्दकन्तं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्द मन्द बरेतं नितान्तम् सदा राम रामेति रामा सदा राममानन्दनिष्कन्दकन्दं पिबन्नन् बहं नन् बहं नैव मृत्योः पिबेमि प्रसादात् सादा तदेव असीदा समेधैरकोदण्ड घोषे रसौमित्रि वन्दे प्रचण्डप्रदावे अलङ्केशकाले रसुग्रीवमित्रि रलामाभिदे लैर अविरासनस्तैरचिन्मुद्रिकाके प्रभक्ताञ्जने राय कर्कप्रकाशैः अमन्दारमूनैरमन्दारमानैः कलामाभिरेलं दैव कर्णकम् असिन्धुप्रकोभैरवंजप्रतापैः रबन्धप्रयाणैरमन्द सीताः अदण्डप्रभासैर कण्डप्रबोधैररामाभिदे जलं दैवतैर् नर हरे रामसीतापते रावणारि हररे मुरारे सुरारे परे हि नयन्तं सदा कालमेव समालोकयालोकया शेषबन्धु नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकै नन्दने च नमस्ते सदा वानरादिष्यम्य नमस्ते नमस्ते सदा रामचन्द्र प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाल प्रसीद प्रसीद प्रबन्नानुकम्बे प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयादम् परं वेदसारं मुदा रामचन्द्रस्य अत्याश्च नित्यं पठन् सन्दतं चिन्तयन् स्वन्तरङ्गे सह एवं स्वयं रामचन्द्रस्य गण्यः सह एवं स्वयं रामचन्द्रस्य गण्यः